काली महालक्ष्मी महासरस्वती स्वरूपिणी नमः नवदुर्गाय नमः चण्डमुण्ड विनाशिनी नमः शुम्भनिशुम्भमर्दिनी नमः महिषासुरमर्दिनी नमः सर्वोपचारार्थे गन्धाक्षरपुष्पाणि प्रार्थनापूर्वक नमस्कारान् समर्पयामि नमः हरिः ओं भूर्भुवः स्वः इति मन्त्रे ध्यानं मम खड्गं चक्रगदेषु चापपरिघाञ्चूलम्बुसन्निं शिरः शङ्खं सन्ददतिं करस्त्रीणां सर्वाङ्गभूषावृतां नीलासमद्युतिमासि पारदशकां सेवे महाकालिकां यामस्त्रौस्रभिदे हरो कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रकपरशुङ्गदेषु कुलिसं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरावादनं शूलं पाशुसुदर्शने जटितिं हस्ते प्रसन्नाननां सेवे शैरिवमर्दिनीम्यहं लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकं हस्तां जे जदतिं कनान्तविलसच्छितां तुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगतां माधारभूतामः पूर्वामन्त्रसरस्वतीं मनुभजे शुम्भादिदेत्यार्दिनीम् ओं महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी नमः चण्डमुण्ड विनाशिनी नमः शुम्भनिशुम्भमर्दिनी नमः महिषासुरमर्दिनी नमः सर्वोपचारार्थे प्रार्थनापूर्वक अनन्तकोटि नमस्कारान् समर्पयामि नमः ओं या श्री स्वयं सुकृतिनां भवने स्वलक्ष्मी पापात्मनां कृतधियां हृदये सुबुद्धिः श्रद्धा सदां कुलजनं प्रभवस्य लज्जातां त्वमृतां स्म परिपालय देवी विश्वं भूर्भुवः महाकाली महालक्ष्मी महासरस्वती नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि त्वमेव माताश्च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या दृढं त्वमेव सर्वं मम देवदेवं भूर्भुवः स्वः महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी नमः चण्डमुण्ड विनाशिनी नमः शुम्भनिशुम्भमर्दिनी नमः महिषासुरमर्दिनी नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि नमः ओम ऐमात्मतत्त्वं शोधयामि नमः स्वाहा ह्रीं विद्यातत्त्वं शोधयामि नमः स्वाहा क्लीं शिवतत्त्वं शोधयामि नमः स्वाहा ओम ऐं ह्रीं क्लीं शिवतत्त्वं शोधयामि नमः स्वाहा हरिः ओं भूर्भुवः स्वं पवित्रे स्तौ वैष्णव्यो सवितृभः प्रसवुत्वनामि छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रभूतस्य जतकामप्रीतिच्छगैमिति मन्त्रैः पवित्रीकरणं हरिः ओं भूर्भुवः स्वः हरिः ओं भूर्भुवः स्वः इति मन्त्रैः हरिः ओं भूर्भुवः स्वः ॐ ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ओम ह्रीं क्लीं श्रीं क्रां क्रीं चण्डिका देवी सपनासनुग्रहं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम श्रीं क्लीं ह्रीं सप्तसती चण्डिके उत्तीर्णं कुरु स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा ओम ह्रीं ह्रीं वं वं ऐं अमृत संजीवनी विद्यामुत्थापय क्रीं ह्रीं ह्रीं वं स्वाहा हरिः ओम इति मन्त्रैः हस्ते जलमादाय अथ देव्याः कवचं ममस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डा देवताङ्गन्यासोत्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः ओम नमश्चण्डिकायै मार्कण्डेय उवाच यद् गुह्यं परमं लोके सर्वरक्षाकरं नृणां कस्यचिदाख्यातं तन्मे ब्रूहि पितामहः ब्रह्मोवाच अस्ति गुह्यतमं विप्रसरभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकृतिताः
उक्तानि एतानि नामानि ब्रह्मणेव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्थाः शरणं गताः न तेषां जयते किञ्चिदं सुवरं नरसङ्करे नापदं तस्य पश्यामि शोकदुःखभयं नहि येस्तु भक्त्या स्मृता नूनं तेषां वृद्धिर्जायते ये त्वं स्मरन्ति देवेशि रक्षसे तान् न संश्रयः प्रेतसंस्था तु चामुण्डा वाराही महिषासना इन्द्रिगज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देवीः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिमलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानि तं देवानां सहिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रियाग्नेयामग्निदेवता दक्षिणे वतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां मारुणि रक्षेद्वायव्यां मृगवाहिनी उदीच्यां पातकौमारी ईशान्यां सुधाधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेद्दस्ताद् वैष्णवी सदा एवं दश दिशो रक्षेत् चामुण्डा सौवाहना जया मे चाकृतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेदुमामूर्धनि व्यवस्थिता मालाधरी ललाटे च ध्रुवो रक्षेति यशस्विनी त्रिनेत्रा च ध्रुवो मध्ये घण्टा च नासिके चक्षिणी शङ्खिनी चक्षुस्वरमध्ये श्रोत्रयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तां रक्षतु कौमारी कण्ठदेशे चण्डिका कण्डिकायां चित्रघण्टा च महामाया च तालुके कामाक्षी चिम्बुकं रक्षेत कामावाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुधरि नीलग्रीवा बहिर्कण्ठे नलिकां नलकुबिरी स्कन्दयोः खड्गिनी रक्षेत् बाहुन्मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चण्डुली शुचौ नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदले सुरधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पुतना कामिका मे जम्बुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फर नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुली सुश्री रक्षेत् पादाधस्थलवासिनी नखान्दंष्ट्राकराली च केशांस्तेवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामासान्यस्ति मेधांसि पार्वती यन्त्राणि कालरात्रि च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे खभेचूडामणिस्तथा ज्वालामुखी नखज्वालामवेद्यां सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षन् मे धर्मधारिणी प्राणापानौ तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षन्नारायणी सदा आयुः रक्षतु वाराहि धर्मं रक्षतु वैष्णवी यश कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशुन् मे रक्षचण्डिके पूतनां रक्षन् महादेवी भार्यां रक्षतु भैरवी पंथानं सुपथा रक्षन्मार्गं क्षेमं करी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यतस्थानं वर्जितं कवचेन्द्रतो तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेच्छो यदिच्छेच्छ भवात् पुनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्राथ लाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरीमतुलं प्राप्स्यसे भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामे स्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् रस्य त्रैलोक्ये स्वपराजितः जीवेद् वर्षशतं सागरमपमृत्युविरजितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषमभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिकाः जलसहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिनीश्च महाबलाः ग्रह भूत पिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवैतालाः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचेरधि संस्थिते मान्योन्नतिर्भवजराग्नस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं दस्ते ससेदवनकारणं तावत् तिष्ठन्ति मेदिन्यां सन्ततिः पुत्रपौत्रिकै देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन समोदते ॐ जगदम्बार्पणमस्तु सत्यादं यजमानस्य कामः हरि ओम अथर्गलास्तोत्रम् ओमस्य श्रीहर्गलास्तोत्रमन्त्रस्य विष्णुर्षिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती वाटाङ्गतेन जपे विनियोगः
ओम नमश्चंडिकायै ओम ऐं मार्कण्डेय उवाच ओम नमश्चंडिकायै मार्कण्डेय उवाच जयन्ती मंगलाकाले भद्रकाली कपालिनी दुर्गाक्षमा शिवा धात्रे स्वाहा स्वधा नमोस्तुते जय त्वं देवी चामुण्डे जय भूतादिहारिणि जय सर्वगते देवी कालरात्रि नमोस्तुते मधुकैटपवित्रा विविधात्र वरदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भजीवनिशुम्भस्य धूम्राक्षसि च मर्दिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि वंदितां ध्रुवके देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्य रूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवदभ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सतनं ये त्वां मर्चयन्ति तः भक्तितः रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विशताना संविधेहि बलमुच्चके ओं रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवी कल्याणं विधेहि प्रमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिररत्न निदृष्टचरणम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्य दुर्भग्ने चण्डिके प्रणताय मेरु रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त संस्कृते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्कृते देवी सस्वतभक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्कृते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सदभाव बुद्धि परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि प्रचंड दुर्दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि भक्तजनोद्दामदत्तानन्देम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नी मनोरमां देहि पन्मनोरुत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नरः स तु सप्तशती संख्या वरमाप्नुते सम्पदाम् ॐ जगदम्बार्पणमस्तु सत्यः सन्तु यजमानस्य कामः अथ कीलकं ममस्य श्रीकीलकमन्त्रस्य शिव ऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विजानीया मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलानि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जापि न सिद्ध्येत न सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमामरः कृत्वा निमन्त्रयामाश सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायस्तु तच्च गुप्तं चकार सः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्राणां सोऽपि क्षेममाप्नोति सर्वमेवं न संशयः कृष्णायं वा चतुर्दश्याम् अष्टम्यं वा समाहितः ददाति प्रतिगृह्णाति नान्यथे सा प्रसिद्धति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्किलां विदायिनां नित्यं जपति संस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवापितस्तस्य भयं क्वापि ह जायते नापमृत्युः संयाति मृतमोक्षमाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वित न कुर्वाणो विनश्यते ततो ज्ञातव्य सम्पन्नमिदं प्रारभ्यते बुद्धेः सौभाग्यादि च यत्किञ्चित् द्रश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परोमोक्षः स्तूयते स न किञ्चनैः श्रीजगदम्बार्पणमस्तु सत्या सन्तु यजमानस्य कामः अथ तान्त्रोक्तरात्रिसूक्तम् ओं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णुरुतरां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हिव सर्कारः सुरात्मिका सुधा त्वम् अक्षरनित्येति धामात्रात्मिका स्थिता अर्धमात्रासिता नित्यायानुच्चार्य विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी प्रातो एतद्धारयति संतो सृजति जगत् त्वेतत्पालिते देवी त्वमस्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगदोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयी भाविनी कालरात्रिर्महारात्रिर्महोरात्रिर्दारुणा त्वं श्रीस्त्वमेश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बुद्धलक्षणा लज्जा पुष्टि तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा संगिनी जापिनी बाणभूषणी परिधायुधा सौम्या सौम्यतरा शेषा सौम्य विजस्थितिसुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यत्किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य शक्तिः सा त्वं किं स्तूयते तदा यया त्वया जगत्त्वष्टा जगत्पातीति जगत् सोऽपि निद्रावसंनीतः कस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणं महमीशानैव च कारितास्ते यतस्तस्त्वं कहस्त्वस्त्वं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वेरुदारे देवी संस्कृतां मोहयितौ दुरादर्शावसुरो मधुकैटभो प्रबोधं च जगत्स्वामिनी यतामच्युतो लघो बोधश्च क्रेतामत्स्य हन्तु मे तु महासुरौ श्रीजगदम्बारमणमस्तु सत्यः सन्तु यजमानस्य कामः अथो नवारणविधिः
ओम गणपतिर्जयति ओमस्य श्रीनवारणमन्त्रस्य ब्रह्म विष्णु रुद्रा ऋषयः गायत्रीष्णिनुष्टुप् छन्दांसि श्री महाकाली महालक्ष्मी महासरस्वती देवता ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्री महाकाली महालक्ष्मी महासरस्वती इति प्रीत्यर्थे जपे विनियोगः अथ हृदया अथ ऋषियादिन्यासः ओं ब्रह्म विष्णु रुद्र ऋषिभ्यो नमः शीर्षे ओं गायत्रीष्णिनुष्टुप् छन्देभ्यो नमः मुखे ओं महाकाली महालक्ष्मी महासरस्वती देवताः हृदये ओं एं बीजाय नमः गुह्ये ह्रीं शक्तये नमः पादयो क्लीं कीलकाय नमः नाभो ओं ऐं क्लीं चामुण्डाय विच्चे नमः करतलकरसपृष्ठाभ्यां नमः करतलकरसपृष्ठाभ्यां नमः हरिः ओं मम भूर्भुवस्वः अथ करन्यासः ओं ऐं अङ्गुष्ठाभ्यां नमः ओं ह्रीं तर्जनीभ्यां नमः ओं क्लीं मध्यमाभ्यां नमः ओं चामुण्डाय अनामिकाभ्यां नमः ओं विच्चे कनिष्ठिकाभ्यां नमः ओं करतलकरसप्र ओं ऐं क्लीं चामुण्डाय विच्चे नमः करतलकरसपृष्ठाभ्यां नमः अथ हृदयादिन्यासः ओं ऐं हृदयाय नमः ओं ह्रीं शीर्षे स्वाहा ओं क्लीं शिखाय वौषट् ओं चामुण्डाय कवचाय ओं विच्चे नेत्रत्रय वौषट् ओं ऐं क्लीं चामुण्डाय विच्चे अस्त्राय फट इति मन्त्रः ध्यानं अथ अक्षरन्यासः ओं ऐं नमः शिखायां ह्रीं नमः दक्षिणनेत्रे क्लीं नमः वामनेत्रे चां नमः दक्षिणकर्णे वुं नमः वामकर्णे डां नमः दक्षिणनासापुटे वीं नमः वामनासापुटे यै नमः वामनासापुटे वीं नमः मुखे चैं नमः गुह्ये अथ दिङ्गन्यासः ओं ऐं प्राच्ये नमः ओं ऐं आग्नेये नमः ह्रीं दक्षिणायै नमः ह्रीं नैऋत्यै नमः ह्रीं नैऋत्यै नमः क्लीं प्रतीच्यै नमः क्लीं वायव्यै नमः ओं चामुण्डाय उदीच्यै नमः ओं चामुण्डाय ईशान्यै नमः ओं ऐं क्लीं चामुण्डाय विच्चे ऊर्ध्वायै नमः ओं ऐं क्लीं चामुण्डाय विच्चे भूम्यै नमः ध्यानं ओं खड्गं चक्रगदेषु चापपरिगाञ्चुलम्बुसन्निं शिरः शङ्खं सन्ततिं करे स्त्रीणां सर्वाङ्गभूषावृतां नीलास्मद्युतिमासि भारतसकां सेवे महाकालिकां यामस्त्रौस्त्रपिते हरौ कमलजो हन्तुं मधुं कैटभम् अक्षस्त्रकपरशं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशुदर्शने जरतिं हस्ते प्रसन्नाननां सेवे शैरीवमर्दिनीं महमहं लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकं हस्ताब्जे जतिं घनान्तविलसच्छितां शितुल्यप्रभां गौरीदेहसमुद्ध्वां जगतां आधारभूतामः पूर्वामन्त्रसरस्वतीमनुभजे शुम्भादिदेत्यादिनीम् ओं भूर्भुवस्वः ओं मां माले महामाये सर्वशक्तिस्वरूपिणि चतुर्वर्गस्त्वयि न्यस्तस्मन्मे सिद्धिदा भव ओं अविघ्नं कुरु माले त्वं गृह्णामि दक्षिणे करे जप काले च सिद्ध्यर्थं प्रसिद्ध मम सिद्धये ओं अक्षरमालाधिपतये नमः सुसिद्धिं देहि देहि सर्वमन्त्रार्थसाधिनी साधय साधय सर्वसिद्धि परिकल्पय मे स्वाहा जपम् ओं ऐं ह्रीं क्लीं ओं ऐं ह्रीं क्लीं चामुण्डाय विच्चे नमः जपम् ओम अक्षरमालाधिपतये नमः सर्वोपचारार्थगन्धाक्षतपुष्पाणिं ध्यायामि चिन्तयामि नमस्कारान् समर्पयामि नमः ओम ऐं क्लीं चामुण्डाय विच्चे नमः जपम् ओम ऐं क्लीं चामुण्डाय विच्चे नमः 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 ओम ऐं क्लीं चामुण्डाय विच्चे नमः
ओम एवं नुक्ले जमुंडे विचरम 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 ओम ऐं ह्रीं क्लीं चामुण्डै विच्चै नमः इति मन्त्रैः जपं मम अनेन पूजनेन चामुण्डा कुलदेवी माता प्रियतां नमः जगदम्बार्पणमस्तु ओम गुह्याति गुह्यगोत्रीत्वं ग्रहणात्मकृतं जपम् ओम गुह्याति गुह्यगोत्रीत्वं ग्रहणात्मकृतं जपं सिद्धिर्भवतु मे देवी तत्प्रसादान् महेश्वरी जगदम्बार्पणमस्तु सत्या सन्तु यजमानस्य कामः अथ सप्तशतीन्यासः हरिः ओं प्रथममध्यमोत्तरचरित्राणां ब्रह्म विष्णुरुद्राऋषयः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः गायत्रीष्णिगृष्टुप्छन्दांसि नन्दा शाकम्भरी भीमाः शक्तयः रक्तदन्तिका दुर्गा ब्राह्मर्यो बीजानि अग्निवायुसूर्यस्तत्त्वानि ऋगुयजुः सामविदाध्यानानि सकलकामनासिद्धये श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे जपे विनियोगः। ओम खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी जापिनी बाणभूषणी परिधायुधा अंगुष्ठाभ्यां नमः। ओम शूलेन पाहि नो देवी पाहि खड्गजाम्बिके घंटासुरेण पाहि चापोज्यानि सुरेण च तर्जनीभ्यां नमः। ओम प्राच्यां रक्ष प्रतिजां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्य मृतस्वरे तर्जनीभ्यां नमः। ओम भूर्भुवस्वः हरिः ओम भूर्भुवस्वः प्राच्यां रक्ष प्रतिजां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्य मृतेश्वरे मध्यमाभ्यां नमः। ओम सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि च अत्यन्तघोराणि ते रक्षास्मं तथा भुवमनामिकाभ्यां नमः। ओम खड्गशूल गदादीनि यानि चास्त्राणि त्र्यम्बिके करपल्लवसंगिनि ते रक्ष्म रक्ष सर्वतः कनिष्ठिकाभ्यां नमः। ओम सर्वस्वरूपे सर्वेषु शक्तिसंयुते भयभीयस्त्राहिनो देवी दुर्गे देवी नमोस्तुते करतल करसभ्रष्टाभ्यां नमः इति करशुद्धिः। हरिः ओम भूर्भुवस्वः सप्तशतीन्यासः ओम एवं खड्गिनी शूलिनी घोड़ा गदिनी चक्रिणी तथा शंकिनी चापिनी बाणाभूषणी परिधायुधा हृदयाय नमः। ओम शूलेन पाहि नो देवी पाहि कनकजम्बिके घंटासुरेण पाहि चापज्यानि सुरेण च शिरसे स्वाहा। ओम प्राच्यां रक्ष प्रतिज्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्य मृतेश्वरे शिखायै वौषट्। ओम सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यन्तघोराणि ते रक्षास्मनुता भुवं कवचाय होम। ओम खड्गशूल गदादीनि यानि चास्त्राणि त्र्यम्बिके करपल्लवसंगिनि ते रक्ष्म सर्वदा नेत्रत्रयाय वौषट्। ओम सर्वस्वरूपे सर्वेशे सर्वशक्ति सौनिते भयभीयस्त्राहिनो देवी दुर्गे देवी नमोस्तुते करतल करस्पृष्टाभ्यामस्त्राय फट इति मन्त्रैः ध्यानम्। ओम विद्युद्धाम समप्रभां मृगपतिं स्कन्दस्थितां भीषणां कन्याभिकरवालखेटविलसद्दस्ताभिधा सहितां हस्तैः चक्रगदाशिखेटविशिखां गुडां तर्जनीं बिभ्राणामरलाप्तिकां सिद्धरां दूर्गां त्रिनेत्रां भजं महाकाली महालक्ष्मी महासरस्वती निर्मचण्डमुण्डविनाशिनी नमः नमः महिषासुरमर्दिनी नमः प्रार्थना पूर्वक नमस्कारान् समर्पयामि नमः नमस्कारान्ते नमः दुर्गाय नमः नमस्कारान् समर्पयामि महिषासुरमर्दिनी नमः नमस्कारान् समर्पयामि नमः नमस्करोमि। ओम दुर्गायै नमः श्री दुर्गायै नमः। अथ श्री दुर्गा सप्तशती पाठः प्रथमोऽध्यायः विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम्। ओम खड्गं चक्रगदे सुजापवृगाञ्चूलं सुवर्णिं शिरः शङ्खं सन्ददतिं करस्त्रीणां सर्वाङ्गभूषावृतां नीलास्मद्युतिमासे पाठदशकां सेवे महाकालिकां यामस्त्रौ सर्पते हरो कमलजो हन्तुं मधुं कैटभम्। ओम नमश्चण्डिकायै। ओम ऐं मार्कण्डेय उवाच ओम सावर्णिः सूर्यतनयो यो मनुकथितेष्टमः निशामय तदुत्पत्तिं विस्तराद्गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोर्वेः स्वारोचिसेन्तरे पूर्वं चैत्रवंशः समुद्भवः सुरथो नाम राजा भूत्समस्य स्थितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वव्रसान् बभूवुः सहस्रबभूवः कोला विध्वंसिनः सदा तस्य तैरभवद्युद्धमति प्रबलदण्डिनः न्यूनैरपि सत्ययुद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरयामातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्ते सदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापरुतं तत्रापि स्वप्रयततः ततो मृगया व्याजेन रथः स्वामी स बुभतिः
एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राक्षि द्विजवर्य समेत सह प्रशान्तस्वापदाकिरणं मुनिशिष्योपशोभितं तत्स्थौ कञ्चिच्चकालञ्च मुनिना तेन सत्कृतः इतश्चेतश्च वितरं तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र मम त्वाकरुष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैर्स्तरसद्भृत्यैर्धर्मतः पालितेन वा न जाने स प्रधानो मे सूरस्ति सदा मतः मम वैरीव संयातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं ते धिय कुर्वन्त्यन्यमयीवृताम् असम्यक् व्ययस्ति लैस्तैः कुर्वद्भिः ततं यजं सन्तितः सोऽति दुःखेन क्षयं कौस्यो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासी वैषमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चकमनेत्रकः सशोकविह कस्मात् त्वं दुर्मन इव लप्स्यसे इत्याकरणीयवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच सतं वैश्यः प्रश्रयावनतनुरूपं वैश्योवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धृणां कुले पुत्रदारिनिरस्तश्च धनलोभादुसात्भिः विहीनश्च धननिदारैः पुत्ररादाय मेदनं वनमभ्यागतो दुःखी निरस्तश्चाप्सबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु ते सा गृहे क्षेमं क्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच ये निरस्तो भवां लब्धैः पुत्रदारादिवृतनेः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्योवाच एवमेतद्यथा प्राह भवान् स्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये हि सन्त्यज्य पितृस्नेहं दुर्लुब्धे निराकृतः पतिस्वजनार्दञ्च हार्दिते समे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं विगुणेषु विबन्धसो तेषां कृते निःश्वासो दोर्मनस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रतिष्ठनिष्ठुरं मार्कण्डेयोवाच ततस्तौ सवितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायं यथार्हन्तेन संविधम् उपविष्टौ कथः काश्चिच्चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छामि एकं वदस्व तत् दुःखायन्मे मनसः स्वच्चित्तां यत्ततां विना मम त्वं गतराज्यस्य महाराज्यङ्गेष्वखिलेष्वपि जानतोऽपि यथाग्नस्य किमेतन्मुनिसत्तमः जानतोऽपि यथाग्नस्य किमेतन्मुनिसत्तमः अयं च निकृतः पुत्रैर्दारिर्वृत्त्यस्वसौजितः स्वजनेन च सन्त्यक्तस्ते सुहारि तथापिति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकानन्दस्य मुटुतः ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग यन्ति चैव पृथक् पृथक् दिवान्धः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्विवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजः सत्य किं तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यते ततोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गान् च वचन्ति सुकणमोक्षादृतान् मोहात्पीड्यमानान् मानुषा मनुज व्याघ्रशापिलासः व्रता मानुषा मनुज व्याघ्रशापिलासः सुतं प्रति लोभाद्वृत्तित्वकाराय नन्वितां किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ग्राणिनामपि चेतांसि देवी भगवती सा बलादाग्रस्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरं सैषा प्रसन्ना नूनां भवति मुक्ते सा विद्या परमा मुक्ते हेतुभूते सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवंस्त्वामहं प्रष्टुं भगवन् का हि सा देवी महामायति यम्बमान् ब्रवीतिं कथमुत्पन्ना सा कर्मास्याश्च किन्तुजः यत्प्रभावा च सा देवी यस्वरूपा यद्विभवा तत्सर्वं श्रोतुमिच्छामि तु ब्रह्मविदं वर ऋषिरुवाच इत्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि ममतावर्ते मोहगर्ते निपातिताः ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर् बहुधा श्रूयते मम देवानां कार्यसिद्ध्यर्थं आविर्भवति सा यदा उत्पन्नोति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णु जगते कारणविकृते आश्चर्यसे समभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ प्रबोधं विष्णुकर्णमलद्भूतौ हन्तुं ब्रह्माणमुदितौ सनाभि कमले विष्णु स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टाव योगनिद्रां तामेकाग्रहृदये स्थितः विबोधनार्थाय हरिर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं संहारकारिणीं निद्रां भगवतीं विष्णुलतुनां तेजसः प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वमिव सदकारः सुरात्मिका सदा त्वम् अक्षरे नित्यधृता मात्रात्मिका सदा
अर्धमात्रसिता नित्याय अनुचार्य विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धारि देवी स्वं त्वयि तत्सृजते जगत् त्वयि तत्पाल्यते देवी त्वं मत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं सिद्धिरूपा च पालने तथा संहृतिरूपान्ते जगदस्य जगत्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिषु दारुणा त्वं श्रीस्त्वमेश्वरीस्त्वं ह्रीं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा संगिनी चापिनी बाणाभूषणी परिदायधा सौम्या सौम्यतराशेषा सौमेभ्यस्ते सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यत्किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य शक्तिः सा त्वं किं स्तूयते तदा या त्वया जगत्त्वष्टा जगत्पातीयते जगत् सोऽपि निद्रावसंनीतः कस्त्वं स्तोतुमेश्वरः विष्णुशरीरग्रहणं महमीशानैव च कारितास्ते यतस्तस्त्वं कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वेरुरारे देवी संस्थिता मोहयितौ दुरादर्शावसरो मधुकैटभो प्रबोधं च जगत्स्वामिनीतामचितो लघुबोधश्च क्रीतामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णुप्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकारणं वेशेन ततः स तद्रसेजतौ मधुकैटभौ दुरात्मा नावतिपीड्य पराक्रमौ क्रोधरतेक्षणामत्तं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुग्रहणो विभोः तावप्यति बलन्मत्तो महामाया विमोहितौ उक्तवन्तौ वरस्मत्तौ व्रीतामिति केशवम् श्रीभगवानुवाच भवेता मध्यमे तुष्टो ममवद्य उवापि किमन्येन वरेणात्र एतावद्निवृत्तं मम ऋषिरुवाच वंशिताभ्यां मिति तदा सर्वमापोमयं जगत् विलोक्यदाभ्यां गृहीतो भगवान् कमलेक्षणः आवां जहिन यत्रोर्विसलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण विच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्थिता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ जय जय मार्कण्डे पुराणे सामणिकमन्त्रदिमात्मेकदम्बार्पणमस्तु सत्यः सन्तयजमानस्य कामः ऐं ॐ द्वितीयोऽध्यायः विनियोगः ॐ मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उषणिच्छन्दः शाकम्भरीशक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यमचरित्रजपे विनियोगः ध्यानम् ॐ अक्षस्त्रकपर्शं गदेशकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च जलमजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने जडतिं हस्ते प्रसन्नाननां सेवे शैरिभमर्दिनीं महामहं लक्ष्मीं सरोजस्थितां महाकाली महालक्ष्मी महासरस्वतीस्वरूपिणीं चण्डमुण्डविनाशिनीं वसुम्भनिशुम्भमर्दिनीं महिषासुरमर्दिनीं च नमस्कारान् समर्पयामि नमः ॐ ह्रीं ऋषिरुवाच देवासुरमबुधयुद्धं प्रणमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रभुन्महिषासुरः ततः पराजिताः देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यते सकृध्वजौ यथा वृत्तं तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशः कथयामासुरदेवाभिभविस्त्रं सूर्येन्द्रियाग्न्यो निगेन्दूनां यमस्य मनुष्य च अन्येषां चाधिकारांस स्वयमेवाधितिष्ठति स्वर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कृतं सर्वम् अमरारे विचेष्टितं शरणं वः प्रपन्नास्मो वधस्तस्य विचिन्तिताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटिकुटिलानरौ ततोति कोपपुराणस्य चक्रिणोदना ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तत्येकं समगच्छत अतीव तेजसः कुटं ज्वलन्तं मे पर्वतं तद्रसोस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभुन्नारे व्याप्तं लोकत्रयं द्विषा यदभुच्छां भवं तेजस्तेन जायते तन्मुखं याम्येन च भवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनेयुग्मं मध्यं चन्द्रेण चाभवत् वारुणेन च जङ्घोरुणितं वस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितें जग्ने तथा पावकतेजसा भ्रुवौश्च सन्ध्यौस्तेजः श्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां सेवा ततः समस्तदेवानां तेजोराशिसमुद्मां तां विलोके मुदं प्रापुरमना महिषाददाः शूलं शूलादिनिष्कृष्य ददौ तस्य पिता पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः खड्गं च वर्णशक्तिं ददौ तस्य हुतासनः मारुतौ दत्तमाश्चापं बाणपूर्णे तथे सुधि वज्रमेन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्य सहस्राक्षो घण्टां मैदावरागजात् कालदण्डादिमोदण्डं पाशं जाम्बुपति ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलम्
समस्त रोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं क्षीरोदश्चामलंहारे मजरे च तथाम्बरे चूडामणिं तथा देव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नुपुरौ विमलौ तद्वत् ग्रीवेयकमनुत्तमम् अङ्गुलीयकररत्नानि समस्तासु च विश्वकर्मा ददौदस्ये परसं जाति निर्मलम् अस्त्राणि अनेकरूपाणि तथा वेद्यञ्जदंसनम् अमलान् पङ्कजां मालां शिरस्युरसिजापराम् अददज्जलदिस्तस्य पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विधानि च ददावसुनियं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्य दत्तेह पृथिवीमाम् अन्यैरपि सूर्यदेवी भूषणैरायुधैस्तथा सम्मान्यतान्नादोच्चैः शाक्तः सम्मुहुर्मुहुः तस्या नादेन घोरेण कृष्णमापुरितन्नभः अमाय तातिमहता प्रतिशब्दो महानभूचक्षुभो सकलालोकः समुदाश्च च कंपिरे चचाल वसुधा चेलो सकलाश्च महीधरा जयति देवाश्च मुदा तामुजो सिंहवाहिनीं तुष्टुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुतस्तुर्दायुधाः आह किं मे तदिति क्रोधादाभासि महिषासुरः अभ्यधावत्ततं शब्दमस्य शैरसुरैर्वृतः सदर्श ततो देवीं व्याप्तं लोकत्रयं द्विषा पादाक्रान्त्या नतभूं किरीटोलिखिताम्बरां क्षोभिता शेषपातालां धनुर्यानि सूर्येण तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृत्ते युद्धं तया देव्या सुरद्विषां सहस्रास्त्रैर्बहुधा मुक्तैरादिपितदिगन्तरं महिषासुरसेनानिश्चिक्षुराख्यो महासुरः युधे चामरश्चान्ये चतुरङ्गबलान्वितः रथानामयुते षड्भिर्भास्करयोधरणे युधे चामरश्चान्ये चतुरङ्गबलान्वितः रथानामयुते षड्भिर्भास्करयोधरणे रथानामयुते हे षड्भिर्वृदकराख्यो महासुरः अयुध्यतायुतानां च सहस्रेण माहनो पञ्चाशद्भिश्च नियुते रसिलोमा महासुरः अयुतानां सतः षड्भिर्भास्करयोधरणे गजवाजी सहस्रौघैरणिकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युध्यत बिडालाख्योयुतानां च सह बिडालाख्योयुतानां च पञ्चाशद्भिरथायुतैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्र युतसो रथनागहैर्वृतः युधो संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रेस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभुन्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधो संयुगे देव्या खड्गैः परशपट्टिशैः केचिच्च चिक्षुभो शक्तिः केचित् पाशंस्तापरे देवीं खड्गप्रहारैस्तु तेतां हन्तुं रजक्रमोः सापि देवी ततस्तानि शस्त्राणि अस्त्राणि चण्डिका लीलयैव प्रतिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तान्ना देवी स्तूयमाना सुरर्षिभिः मुमोच्चासुरदेहेषु सहस्राणि अस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतशतो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुतासनः निःश्वासान् मुमोच्चयांश्च युध्यमाना रणम्बिका त एव सद्यः सम्भूतः गणः शतसहस्रशः युधुस्ते परशुभिर्बिन्दिपालासि पट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपब्रह्मिताः अपादयन्त पटहान् गणान् सङ्गासदापरे मृदङ्गांश्च तथैवान्ये तस्मिन् युध्ये महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टासुरविमोहितान् असुरान् भुविपाशेन बद्ध्वा चान्यन्न कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातसिदापरे विपोथिता निपातेन गदया भूविशेरते वेमुश्च केचिद्रुधिरं मूसलेन वृषमताः केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसि निरन्तराः सरौघेण कृता केचिन्द्रनाजिरे स्येनानुकारिणः प्राणान् मोचोऽस्य दशादना केशांश्चित् बाहवश्छिन्नाश्छिन्नग्रीवारदापरे श्रीरांसि पेतुरन्ये सामान्यमध्ये विचारिताः विच्छिन्नजङ्गासुतपरैर्पेतुर्म्यं महासुरः एकभा भक्षितृणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि परिताः पुनरुत्थिताः कबन्धायोधरदेव्या गृहीतप्रमादिताः नरुतश्चाप्सरे तत्र युद्धे तुरीलयाश्रिताः कबन्धाश्छिन्नशिरसः खड्गशक्तियुष्टिपाणयः तिष्ठतिष्ठेति भासान्तो देवी मन्यमासुरः पाटितौ रथनागा स्वैरसुरैश्च वसुन्धराः अगम्या चाभवत् तत्र यत्राभूत्तमहारणः शोणितौ गा महानद्यः सद्यस्तत्र प्रशस्त्रुवो मध्ये च सुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसूराणां तदाम्बिका निनियक्षयं यथा वनेस्तृदाडो मातनयं स च सिंहो महानादमुत्सृजन्तोतकेसरः शरीरेभ्यो मरारेण वसूनेव विचिन्वते
देव्या गणेशतैस्तत्र कृतं युद्धम् आसुरैः यथैषां तत्सर्वदेवाः पुष्पवृष्टिमुचो दिवि ॐ जय जय मार्कण्डेय पुराणे शरणिकमन्वन्तरे जगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य कामाः तृतीयोऽध्यायः ध्यानम् ओम उद्यद्भानु सहस्रकान्तिमरुणाक्षौ मां शिरो मालिकां रक्तालित्तपयोधरां जपवटीं विद्यामपि तिम्बरं हस्ताब्जै ददतिं घनन्तविलसत् हस्ताब्जै ददतिं त्रिनेत्रविलसद् वक्त्रारविन्द्रस्त्रियं देवीं बद्धहिमां सुरत्नमुकुटसां वन्दे रविन्दस्थिताम् ओम ऋषिर्वाच ओम निहन्यमानं दत्सिन्यमवलोक्य महासुरः सेनानिस्तिक्सुरकोपाढ्यविद्युताम्बिकां सदेवीं सरवर्षेण ववर्षमसुरेसुरः यथा मे रुगिरे शृङ्गं तोयवर्षेण तोयदः तस्य चित्वा ततो देवी लीलयैव सरोत्करान् जगान तुरकान् बाणान् नियन्तां तेवाजिनां चिच्छेद च धनुष्वद्योधनं चाति समुच्छ्रितः विव्याध देवका चैव गात्रेषु छिन्नधन्वानमासुकैः सच्छिन्नधन्वा विरतो हतासु हतसारथैः अभ्यदावत्ततां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगान भुजे सव्य देवीमप्यदिव्यगामान् तस्याः खड्गो भुजं प्राप्य बफालनृपनन्दन ततो जगराः शूलं स्वकोपादृणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्यं महासुरः जाज्वल्यमानं तेजोभिरविबिम्बविमम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चतः तच्छूलं शतघातेन नितं स च महासुरः हृदे तस्मिन् महावीर्य महिषस्य च मुपतौ आजगाम गजारूढश्चामरस्त्रिदसादनः सोऽपि शक्तिममोच्चाथ देव्यास्ताममिकान्तृतम् ओङ्काराभ्यता भूमौ पातयामास निष्प्रभां भगनां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदभिषाचनात् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चेत्रिधारिणा युध्यमानो ततस्तस्तु तस्मान्नागान् महिंगतो युधातेति संरब्धिर्प्रहारेणैः ततो वेगात् कमुत्पत्य निपत्य च मृगारिणा कप्रहारेण शिरस्तामरत्य पृथक्कृतम् उदग्रश्च ऋणे देव्या शीलावृक्षादिबृहतः दन्तमुष्टितलेश्चैव करालश्च निपातितः देवी क्रुद्धा गदापादैश्चूर्णयामास चोद्धतं वास्कलं भिन्निपालेन बाणैस्ताम्रन्धन्तकम् उग्रास्य उग्रवीर्यञ्च तथैव च माहनुम् त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्य सिनाकायात् पातयावस वै शिरः दुर्धरं दुर्मुखं च वौ शरीरिणीयमक्षयम् एवं संक्षीयमाणे तु सुसेनीय महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित् तुण्डप्रहारेण खुरक्षेपय सदा परान् लाङ्गुलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन भ्रमणवीक्षुणा महिषस्य वेगेन कांश्चिदपरान् नागेन भ्रमणेन च निःश्वासान् पवनेनान्यान् पातयामास भूतले निपात्य प्रमतानिकमभ्यधावत सोऽसुरः सिंहमहन्तु महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः खुरक्षुणमहितलः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप च ननाद च वेगेन भ्रमणवीक्षुण महितस्य व्यसिर्यतः लाङ्गुलेन हतश्चाब्धिः प्लावयामास सर्वतः ततः शृङ्गविभिन्नात् स खण्डं खण्डमिव जनाः श्वासानिलास्ताः सतसो नभसोचलाः इति क्रोध समात्मा तामापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदा करोत् साक्षिप्त्वा तस्य वैपासं तं बद्धं महासुरं तत्याजं माहिषं रूपं सोऽपि बद्धो महामृते ततः सिंहो भवत्सद्यो यावत् तस्य अम्बिकाशिरः छिण्डति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽपुन्माहुजः करेण च महासिंहं तं चकर्ष जगर्ज च कर्षतस्तु करं देवीं खड्गेन निरक्रन्दत ततो महासुरो भूयो माहिषमपुरासितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं वपौ पुनश्चैव जः सारुणलोचनः ननर्द चासुरः सोऽपि बलवीर्यमरोधतः विषाणाभ्यं च चिक्षेप चण्डिकां प्रतिभूतनान् सा च तान् प्रहितास्तेन चूर्णयन्ति सरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरम् देव्योवाच गर्ज गर्ज क्षणं मूढमधु यावत् ब्राह्म्यहं मया त्वयि हतेत्रैव गर्जिष्यन्त्या सुदेवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातुं महाष्टुलं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजं मुखात् ततः अर्धनिष्क्रान्त एवासीद्देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हा कृतं सर्वं दैत्यसैन्यं ननासदत् रहसं च परं जगमो सकला देवतागणाः तुष्टपुष्टां सुरादेवीं सह देव्यर्महर्षिभिः
जगुरुगन्धर्वपतयो नन्दतोश्चाप्सरोगणाः ॐ जय जय मार्कण्डे पुराणे सावर्णिके मन्त्रदिमात्मे जगदम्बार्पणमस्तु सन्ध्या सन्तु यजमानस्य कामः। चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्रभां कटाक्षौररिकुलभेदां मौलिं बध्यन्दुलेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करेरुद्धहन्त्रीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसां पुरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामेः। ॐ भूर्भुवस्वः महाकाली महालक्ष्मी सरस्वती स्वरूपिणी नमः चण्डमुण्डविनाशिनी नमः सुम्बडिसुमर्दिनी नमः महिषासुरमर्दिनी नमः प्रार्थनापूर्वक नमस्कारान् समर्पये नमः कुलदेवी नमः प्रार्थनापूर्वक नमस्कारान् समर्पये नमः। ॐ ऋषिरुवाच ॐ सक्रादय सुरगणानि हते दिवीर्ये तस्मिन् दुरात्मनि सुरारिबले च दिव्यातां तुष्टभो प्रणति नम्रशिरोधरां सा वाग्भिः प्रहर्षफलकोद्गमचारुदेहः देव्या यजातमिदं जगदात्मशक्त्या निशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामेकलदेवमहर्षिपूज्यां भक्त्या नतः स्मि दधातु शुभानिशानः यस्याः प्रभावतुलं भगवान् अनन्तो ब्रह्मा हरश्च नैव वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय च शुभवैश्यमतिं करोतु या श्री स्वयं सुकृतिनां भवने त्वलक्ष्मीः पापात्मनां कृत्यामते सुबुद्धिः श्रद्धा सतां कुलजनं प्रभवशिलज्जातां त्वां नतः स्म परिपालय देवी विश्वं किमवर्णयाम तव रूपं किञ्चमेतत् किञ्चातिवीर्यमसुराक्षयकारि भूरि किंचा हवेषु चरितानि तवाद्भुतानि सर्वेषु देव्येषु तदेव गणाधिकेषु हेतुः समस्तजगतां त्रिगुणात्मिदोषरे नग्नायसे हरिहरादिभिरपि पारा सर्वाश्रयाखिलविदं जगदं सभूतं अव्याकृतः परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयन्ति सकलेषु मुखेषु देवी स्वाहा शिवै त्रिगुणस्य च तृप्तिहेतु रुच्चार्यसे तमदैव जने स्वधा च या मुक्तिहेतुरविचिन्त्य महावृता त्वमव्यस्यसे सुनिनेत्रे तत्त्वसारेः मोक्षार्थभिर्मणिभिरस्त समस्तदोषर्विद्यासि स भगवती परमाहि देवी शब्दात्मिकाशुर्मनर्जि संविधानम् उद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमात्रिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरणवरसङ्गा श्रीकैटभारिहृदयकृता शिवासा गौरी त्वमेषु शिमूलीकृतप्रतिष्ठा ईषत्सहा सिंहलं परिपूर्णचन्द्रबिम्बानुकारि कनकोत्तमकान्तिकान्तम् अद्यद्रुतं प्रहृतमात्मरुसारदापि वक्त्रं विलोकसामयसासुरेण दृष्ट्वा तदेवी कृतं प्रकोपितान् भ्रुकुटीकरालमुद्यच्च साङ्कसदच्छवियन्न सद्यः प्राणान् मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयसि भवति कुलानि विघ्नातमेतदुनैवेतस्तमेत नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां येषां सीदति धर्मवर्गः धन्यास्त एव निवृत्तात्मजवृत्तिधारा येषां सदा विवेदा भवति प्रसन्ना धर्म्यानि देवी सकलानि सदैव कर्माणि यत् यादृतः प्रतिदिनं सुकृते करोति स्वर्गप्रयान्ति च ततो भवति प्रसादा लोकत्रये विफलदानं देवी तेन दुर्गे स्मृता हरसि भीतिमस्य सृजन्तः स्वस्ते स्मृतामतिमतीव समां ददासि दारिद्र्य दुःख भयहारिणी का तु धन्या सर्वप्रकारकरणाय सदर्शिता विरहते जगरुपैति सुखं तदैके कुर्वन्तु नाम रकाय चिराय पापम् स्वरूपं रूपं तथैतदविचिन्त्य मन्ये विरियञ्च हनुदेव पराक्रमाणां वैरि स्वपे प्रकटते द्वयात्वयर्थं केनुपमा भयो भवतु तेषि पराक्रमस्य रूपं शत्रुभयहार्यति हारिपुत्र चित्ते कृपा समुरनिष्ठुरता दृष्ट्वा त्वय्येवि देवो नेत्रेऽपि त्रैलोक्यमेतदखिलं त्रिपुरारिपुनाशनेन त्रातं त्वया समुन्नधनितेऽपि हत्वा नीतादिवं रिपुगुणा भयमप्यवास्तमस्माकमुन्मदसुरारिभवं नमस्ते ॐ शूलेन पाहि नो देवी पाहि कनकनिजाम्बिके घण्टासुरेण पाहि चापर्यानि सुरेण च प्राचीयं रक्ष प्रतिजां च जनिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्य तस्वरे सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चाचिन्तघोराणि तै रक्षास्तनता भुवम् खड्गशूल गदादीनि यानि शास्त्राणि त्र्यम्बिके करबल्लव संगणिते लक्ष्मण रक्ष सर्वतः ऋषिरुवाच ॐ एवं सुता सुरैर्देव्यै कुसुमेनन्दनोद्भवैः अर्चितां जगदां धात्री तथा गन्धर्वनिपनेः भगवत्या समस्तैर्धूपरिशुधूपिताः प्राह प्रसाद सुमुखे समस्तनान् प्रणतान् सुरान् देव्युवाच व्रियतां त्रिदशा सर्वै तस्मत्तो विमर्जितं देवाहुचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदयस्त्वयास्माकं महेश्वरी संस्मृता त्वन्नो हिंसेताः परमापदः यश्चमर्त्यस्तवैरेभिस्त्वं स्तोष्यत्यमलानने तस्य वितद्विभवरिधनदानादिसम्पदां वृद्धैः स्मृत्प्रसन्ना त्वं भविताः सर्वदाम्बिके ऋषिरुवाच इति प्रसादिता देवै जगतो तदात्मनः तथैति कृत्वा भद्रकाली बहुवान् नृप इत्येतत्कथितं भूपसम्भूता सा यथा परा देवी देव शरीरेभ्यो जगत्रयितैषिणी पुनश्च गौरीदेहात् सा समुद्भूता यथा भवत् वधाय दुष्टादित्यानन्दसंवनिर्भयोः रक्षणाय च लोकानां देवानुपकारिणे तच्छृणुस्व मया ख्यातं तदा यथावत् कथयामि ते ह्रीं ॐ जय जय मार्कण्डेय पुराणे सावणिके मनोत्रयमात्मे जगदम्बार्पणमस्तु
हतिः सन्तु यजमानस्य कामः सफला सन्तु मनोरथः। पंचमोऽध्यायः विनियोगमस्य श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः ब्राह्मणी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपम्। महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम् हरिः ओं भूर्भुवस्वः। ओं घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकं हस्ताब्जदिं घनान्तविलसच्चितां सतुल्यप्रभां गौरीदेहसमुद्भवां जगदां माधारभूता महापूर्वा मन्त्रसरस्वतीमनुभजे शुम्भादित्यधिं। ओं क्लीं ऋषिर्वाच पुरा शुम्भनिशुम्भाभ्यां असुराभ्यां सजीवतये त्रैलोक्यं शग्नभागाश्च रतामद्बलाशया तावेव सुरितां तद्वद्धिकारं तदेन्द्रमं। कौबेरमथयाम्यं च चक्रान्ते वर्णस्य च कौबेरमथयाम्यं च चक्रान्ते वर्णस्य च तावेव पवनर्धिं च चक्रतुर्वनितकर्म च ततो देवा विनुदता भ्रष्टराज्याः पराजिताः रताधिकारास्त्रिदशहस्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजितां तयास्माकं वरो दत्तो यथा वस्तु स्मृता किलाः भवतां नाशयिष्यामि दक्षिणात् परमापद इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवो देवाहुचो नमो देव्यै महादेव्यै शिवाय सदं नमः नमः प्रकृते भद्राय नियतः प्रणता स्मृतां रौद्राय नमो नित्याय गौर्ये धात्रे नमो नमः ज्योत्स्नाय चेन्दुरूपिण्ये सुखाय सदं नमः कल्याण्ये प्रणतां वृद्ध्ये सिद्ध्ये कुर्म्ये नमो नमः नैऋत्ये भूभृतां लक्ष्म्ये सर्वाण्यते नमो नमः दुर्गायै दुर्गपाराय साराय सर्वकारिण्ये ख्यात्ये तथैव कृष्णाय धूम्राय सदं नमः अति सौम्याति रौद्राय नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति सप्तता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतने दिव्यते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रांतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्य सिद्धा जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरेः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि अभियन्तु जापदः या साम्प्रतं चोद्धृतदेत्रापिते सरस्माभिरिचा च सुरे नमस्यते या च स्मृतदक्षिणमेव मन्दिरः सर्वापदो भक्तिविनम्रमूर्तिभिः ह्रीं ऋषिर्वाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्ययौतो ये जाह्नव्यानुपनन्दनः सा ब्रवीतान् सुरान् सुब्रद्भवद्भिः स्तूयते त्रका सरिडकोशतश्चास्याः समुद्भूता ब्रवीचिवा स्तोत्रं ममैतत् क्रियते सुम्बदेत्य निराकृतैः दैवैः समेतैः सुमरे निशुम्भेन पराजितैः शरीरकोशाद्यतश्चास्याः पार्वत्यानि स्मृताम्बिका कौशिकीति समस्तेस्तु ततो लोकेषु गीयते तस्यां विनिर्गतायान्तो कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताशया ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं तदुरसदण्डमुण्डश्च भृत्युसुम्बनिसुम्बयोः ताभ्यां सुम्भय चाख्या अतीवं सुमनोहरा काप्यास्ते स्त्रीमहाराज भाषयन्ति हिमाचलं नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यशब्दे विगृह्यतां सा सुरेश्वरः स्त्रीरत्नमतिचार्वङ्गी द्यौतयस्ते दिशस्पृशा
सा तु तिष्ठति दैत्येन्द्रस्तां भवान् द्रष्टुमर्हति यानि रत्नानि मनयो गजास्वादिनि मे प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते ग्रहे ऐरावतः समानितो गजरत्नं पुरन्दात् पारिजाततरुच्चायं तथैवोच्चैः श्रवाहयः विमानं हंससंयुक्तं मे तत्तिष्ठति तेङ्गणे रत्नभूतं यानि तं यदा सिद्धविद्यसोद्भुतं निधीरे स महापद्मः समानितो धनेश्वरात् किं जलकिनीं ददौ चाब्धि माला ममलानपङ्कजां छत्रं ते वरुणं गेहजां काञ्चनस्त्रावितिष्ठति तथायं सिन्दनवरो यः पुरासीत् प्रजापतेः मृत्युरुत्क्रान्तिदा नाम शक्तिरसतया रता पाशः सलीलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यवग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तानि आरतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मन्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः स तदा जन्ममुन्नयोः प्रेषयामास सुग्रीवं दूतं देव्यामासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्य तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राह सलक्षणं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भः त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशं ह्यागतः अव्याहताग्नः सर्वासु यः सदा देवयोनिसो निर्जिता किल दैत्यारैः स यथाः शृणुषु तत् मम त्रैलोक्यमखिलं मम देवावसानुकाः यज्ञभागानां सर्वानुपास्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वस्यान्यशेषतः तथैव गजरत्नं च रत्वा देवेन्द्रवाहनं क्षिरोदमतनोद्भूतमस्वरत्नममामरेः उच्चैः श्रवससङ्गं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु स्वर्गेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा ममानुजन्मापि निशुम्भं मुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमेश्वरी मतुलं प्राप्स्यसे भूतले पुमान् परमेश्वरी मतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतामृतः ऋषिरुवाच इति युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा येदं दारिति जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या तत्क्रियते कथं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चादिपितादृशः किं त्वत्र यत्प्रतिज्ञातुं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं विपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु संभोक्त्रः निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाकृतः त्रैलोक्ये कः पुमान् तिष्ठेदग्रे शुम्भनिशुम्भयोः न अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयासस्य सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवमागमिष्यसि देव्युवाच एवमेतद्बलिं शुम्भो निशुम्भश्चापि तादृशः एवमेतद्बलिं शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञामि यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यद्येतत्सर्वमादृतः तदा चक्ष्मा सुरेन्द्राय स च युक्तं करोतु तत् ओम जय जय मार्कण्डेय पुराणे श्रवणे मनुत्तरदिमात्म्य जगदम्बार्पणमस्तु सत्यः सन्तु यजमानसीमा कामः षष्ठोऽध्यायः ध्यानम् ओम नागाधीश्वरविष्टनां मणिफलोत्तम स्वरूरत्नावली भास्वद्देहलतां दिवाकर्णिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनिरजकरां चन्द्रार्धचूडाम्बरां सर्वगणेश्वर भैरवां कौन्डिल्यं पद्मावतीं चिन्तये ओम ऋषिरुवाच इत्याकरणीय वचो देव्याः सदूतमर्षपुरितः समाजष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकरणीयासुरार्ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनः सुत्वं सुसैन्यपरिवारितः तामानय बलाद्दष्ट्वां केशाकर्षणविवलं तत्परित्राणदः कश्चिद्यदीव तिष्ठति परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाग्नप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ट्या सहस्राणां मसूराणां द्रुतं निजो स दृष्ट्वा तां ततो देवी तु हिनाचलसंस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्यादि भवति मद्भर्तारमुपैषति ततो बलान् नयामि यस्य केशाकर्षणविहुलां देव्युवाच
दैत्येश्वरेण पहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहं ऋषिरुवाच इति युक्तः सो विधावत्ताम् असुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकारां विकारतः अथ क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्ष सायुके तीक्ष्णैस्तथा शक्ति परस्वधे ततो धूतषडकोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्याः स्ववाहनः कांश्चित् करप्रहारेण दैत्यानासीन चापरान् आक्रम्य चाधरेणान्यान् सजगान महासुरान् केषांश्चित् पाटयामास नखे कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठात् दन्येषां हृतकेसरं क्षणेन तद्बलं सर्वं क्षयं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्यं निहन्तं धूम्रलोचनं वदं च क्षयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास ततौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलिर्बहुभिः परिवारितौ स तत्र गच्छत गत्वा च सासमानीयतां लघु केशे स्वाकृष्य बद्ध्वा वा यदि व संशयोयुधे तदा शेषायुधे सर्वैरसुरैर्निहन्तां तस्यां हन्तायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामदाम्बिकाम् ओम जय जय मार्कण्डेय पुराणे श्रवणकर्मन्तरे महात्म्य जगदम्बार्पणमस्तु सत्यासन्तयमानसुकामः सप्तमोऽध्यायः ध्यानम् ओम ध्यायेयं रत्नपीठं सुकलपरितं शृण्वन्तीं श्यामलाङ्गीं न्यस्ते काङ्ग्रीं सरोजे ससितकलधरां वल्लकीं वादयन्तीं कलहाराबद्धमानां नियमितविलसच्चौलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रं मधुरमधमदां चित्रकोद्भासिबालाम् ओम ऋषिर्वाच आज्ञप्तास्तैस्ततो दैत्याश्चण्डमुण्डकरोपरोगमाः चतुरङ्गबलोपेता येयुर्यद्भ्युदितां यथा तद्रसुस्ते ततो देवी विशुद्धासां योषितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तं समादातुमुद्यमं चक्रुरुदिताः आकृष्टचापाशिराः सदान्यत् समीपकाः ततः कोपं चकारोच्चैरम्बिकादाननिर्गते कोपेन चास्यावदनं वसीवर्णमबुद्धता भ्रुकुटिकुटिला तस्य ललाटफलका धृतं कालीकरालवदना विनिष्क्रान्तातिभासिनी विचित्र कटवांगधरा नलमारा विभूषणा द्वीपी चर्म परिघाना शुष्कमांसादि भैरवा अति विस्तारवदना जिह्वाललन भीषणा निमग्ना रक्तनयना नादापूरित द्विमुखा सावेगेन विपरीता घातयन्ति महासुरान् सैन्ये तत्र सुरारिणामपक्षे तत्परं पार्षणीन्द्रान् कृशग्राही योध घण्टासुनिमोहितान् समादायैकहस्तेन मुखे चिक्षेपवारणा तथैव योधं तुरगे रथं सारथिनाशः निक्षिप्य वक्त्रेदशनैश्चर्वयन्त्रेति भैरवम् एवं जग्राह केशेषु ग्रीवायमतजाप्रं पादेनाक्रम्य चैवान्यमुरथान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा परे मुखेन जग्राह रुषादशनैर्वधिजान्यपि बलिनां तद्बलं सर्वं मसूराणां दुरात्मनां मर्दा भक्षयेच्चान्यन्याश्चादानयत् तथा असिना निहताः केचित् कटवाङ्गताडिताः जगमुर्विनाशमसुरा दन्ताग्राभिः हतास्तथा क्षणेन तद्बलं सर्वं मसूराणां निपातितं दृष्ट्वा चण्डो विनिद्रावतं कालीमतिभीषणां सरवर्षैर्महाभीमें भीमाक्षिन्तं महासुरः छादयामास चक्रैश्च मुण्डक्षित्यैः सहस्रशः तानि चक्राणि अनेकानि विसमानानि तन्मुखं बभूर्यथार्कबिम्बानि सुबहुनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवदना कालीकरालवक्त्रान्तर्दुर्दशदशोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाचनत् अथ मुण्डो व्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गाभिधमृषा हत शेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्ड आट्टहासमिश्रमभ्येति चण्डिकां मया तवात्र उपहृतो दण्डमुण्डो महापशो युद्धयज्ञे स्वयं शुम्भं निशुम्भं च महे हनिष्यसि ऋषिरुवाच तामानीतौ ततो दृष्ट्वा
चण्डमुण्डौ महासुरौ उवाच कालीं चामु उवाच कालीं कल्याणीं ललितं चण्डिकावाच यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति। ओम जय जय मार्कण्डेय पुराणे श्रावणे मनुस्मृति महात्म्य जगदम्बार्पणमस्तु। सत्याः सन्तु यजमानस्य कामः। अष्टमोऽध्यायः ध्यानं मरुणां करुणां तरङ्गिताक्षीं धृतपाशाङ्कुशचापबाणहस्ताम् अणिमादिभिरावृतां मयूखे रहमित्येव विभावये भवानीम्। ओम महाकाली महालक्ष्मी महासरस्वत्यै नमः। सर्वोपचारार्धगन्धाक्षतपुष्पाणि समर्पयामि नमः। नमस्कारान् समर्पयामि ध्यायामि चिन्तयामि। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेषु सुरेश्वरः ततः कोप पराधीन चेतः सम्प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिर्दायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु सुबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाग्नया कालकादोरदामौर्याः कालिकेयः सतासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्य सुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यः सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं यास्वनेः पूरयामास धरणी गगनान्तरं ततः सिंहो महानाद मतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपब्रह्मयत् धनुर्जया सिंहघण्टानां नादापूरितजनमुखा निनादेर्भीषणः काले जिगीय विस्तारितान्ना तन्निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तकाली च सरोषेः परिवारितः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णुना तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैस्तम्बिकाम्योः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वद्देव हि तत्शक्तिरसुरान् युध्यमायौ हंसयुक्त विमानाग्रे साक्षसूत्रकमण्डलोः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी स्वरूपेण त्रासयामास माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाही वलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्यायौ दैत्या नंबिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शंखचक्र गदासारंग खड्गहस्ता विपाजयौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्यायौ तत्र वाराहिं बिभ्रतिं तनुं नारसिंहे नृसिंहस्य बिभ्रतिं सदृशं वपुः प्राप्ता तत्र सटाक्षेपनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा चक्रस्तथैव सा ततः परिवृतस्ताभिरीशानदेव शक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्या चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरतियुग्रा शिवा सततिनादिनी सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवान् पार्श्वं शुम्भे शुम्भयोः भुवि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चार्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रलभतां देवाः सन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छतः बलाबले पादधः चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मत्स्यिभः पिशितेन वः यतो नियुक्तो दैत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागताः तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमर्षा पूरिताः जग्मुर् यत्र कात्यायनी स्थिताः ततः प्रथममेवाग्रे सरशक्तियुष्टिवृष्टिभिः भवर्षहृदतामर्षां स्तां देवीमरारयः सा च तान् प्रहितान् बाणान् स्थूलशक्तिपरस्वधान् चिच्छेद लीलयाद्मात धनुर्मुक्तिर्महेशुभिः तस्याग्रतस्तथा काली सरो स्थूलपातो विदारितान् खटवाङ्गपोथितांश्चारीन् कुर्वती विचरतदा कमण्डलु जलाक्षेप हत विजयन् हतौजसः ब्रह्माणि चाकरोत् शत्रुन्येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्या जगान कौमारी तथा शक्त्यादिकोपना देवी
इन्द्रिकुलीसपातेन सतसोदेति दानवाः पेतुर्विदारितः पृथिव्यां रुधिरौघप्रवशिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्राक्षत वक्षसः वाराहमूर्त्या निपतं चक्रेण च विदारिताः नखैर्विदारितास्तान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाटहसा चण्डाट्टहासेरसुराः शिवदूत्य विदूषिताः पेतो पृथिव्यां पतितां स्तांश्चखादाथ सा तथा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभिपैर्विविधैर्नेसुर्देवादिसैनिकाः पलान् दृष्ट्वान् दैत्यान् गणादितान् योद्धुमव्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमपतस्तस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदा सुरः युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चेन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिसेन हतस्यासु बहुशस्त्रावशोणितं समुत्तस्थोस्ततो योद्धास्तद्रूपा तत्पराक्रमाः यावन्तः परितास्तस्य शरीरात् रक्तसम्भवः तावन्तः पुरुषाज्जातास्तद्वीर्यबलविक्रमाः ते चापि युधुस्तत्र पुरुषात् रक्तसम्भवाः समं मातृभिरतियुग्रशस्त्रपातात् भीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदाः ववाह रक्तं पुरुषात् ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानतं गदया ताडयामास ऐन्द्रितमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुद्रस्त्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्या सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेन सञ्चतसोऽसुराः तैश्चासुरासुरक्सम्भूतेरसुरे सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजगमनुत्तमम् तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानि न वेगिना भक्षयन्ति चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणान् त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इति उक्त्वा तं ततो देवी शूलेनाभिजगानतं मुखेन काली जग्रहे रक्तबीजस्य संवृतं ततो सा वा जगानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशस्त्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च संवृतं देवी शूलेन वज्रेण बाणैरसभिर्वृष्टिभिः जगान रक्तबीजं तं चामुण्डा पीतसंवृतं स पपात महीपृष्ठे शस्त्रसङ्घसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलं भवापोस्त्रेदशां नृप तेषां मात्रो गणोज्जातो नरदाश्रममदोद्धतः ओम जय जय मार्कण्डेय पुराणे धावनिके मनन्त्रदिमात्म्य जगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य कामः नवमोऽध्यायः ध्यानं हरिः ओं भूर्भुवस्वः ओं बन्धूककाञ्चननिभं रुचिराक्षमालां पासां कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलां वरणं त्रिनेत्रं मर्दाम्बिके समनिसम्मपुराश्रयामि ओं राजोवाच विचित्रमिदमाख्यातं भगवन् भवतां देव्याः चरित्रमाहात्म्यं रक्तबीजवधाश्रितम् भूयश्चेष्ठाम्यहं श्रोतुं रक्तबीजनिपातिते चकारशुम्भो यत्कर्म निःशुम्भश्चापि कोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हते स्वनीयसुजाहवे हन्यमानं महासैन्यं विलोक्यामर्थमुद्वहन् अभ्यदा वह्निशुम्भोध मुख्या स्वसेनया तस्या कृतस्तथा पृष्ठे पार्श्वयोश्च महासुराः
संदष्टौष्टपटा क्रुद्धा हन्तुं देवुपायोः आजगाम महावीर्यः शुम्भोऽपि शुभलेवृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः ततो युद्धमतीवासिद्देव्या शुम्भनिशुम्भयोः सरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तां स्वरांस्ताभ्यां चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्म चादाय सुभ्रवम् अताडयन मुद्नि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी सुरप्रेणासिमुत्तमम् निशुम्भस्या सुचिच्छेद चर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवः आयान्तं मुष्टिपातेन देवी तच्चापि चूर्णयत् आविद्याथं गदासोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मतुमागता ततः परशु हस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणोघैरपातयत भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः भयो हन्तुमम्बिकां तरतस्तथात्युच्चे गृहीत परमायुधेः भुजैरष्टाभिधतुलैर्देव्याभ्यासे सम्भवो नभः तामायान्तं समालोक्य देवी शङ्खमवादयत् जिहाशब्दं चापि धनुषश्चकारातिव दुःसहम् पूरयामास ककुभो निजघण्टासुनेन च समस्तदैत्यसैन्यानां तेजोवधविदायिना ततः सिंहो महानादैस्त्याजिदेवो महामदेः पूरयामास गगनं गां तथैव दिशो दिशः ततः काली समुत्पद्य गगनं स्ममताडयत् कराभ्यां तन्निनादेन पार्श्वनास्ते शिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः ते हि शब्दे रसुरास्त्रेषु शुम्भकोपं परं यजुः दुरात्मं तिष्ठतिष्ठेति व्याजहाराम्बिकां यदा तदा जयेत्यभीतं देवैराकाशसंस्थितैः शुम्भेना गत्या शक्तिर्मुक्ता ज्वालादिभीषणा आयान्ति वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनीः स्वनो घोरो जितवान् मणिपते शुम्भमुक्तान् स्वरान् देवी शुम्भस्तत्प्रहितान् स्वरान् चिच्छेद स्वसुरैरुग्रेः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानतं स तदा विहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघान शरैर्देवीं कालीं केसरिणं तथा पुनश्च वज्रपातेन पुनश्च कृत्वा बाहूनामयुतं दजुनेश्वरः चक्रायुद्धेन द्वितीयश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गातिनाशिनी चिच्छेद तानि चक्राणि स्वसुरैः सायकांस्ततान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुं दैत्यसेना समावृतः तस्या परत एवासु गदां चिच्छेद चण्डिका खड्गेन सितधारेण स च शूलं समादधे शूलहस्तं समायान्तं निशुम्भममरार्दनं हृदि विव्याध शूलेन वेगाविद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयानिः श्रुतो परं महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहर्ष्य सोनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावापतत भुवि ततः सिंहश्चखादोग्रं दंष्ट्राक्षुणशिरोधरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्नाः केचिन्नेसुरमहासुराः ब्रह्माणि मन्त्रपूतेन तोयेनानि निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतु सदा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डं च चक्रेण वैष्णव्या दानवाः कृताः वज्रेण चेन्द्रिहस्ताग्रविमुक्तेन तथा परे केचिद्विनेसुरसुराः केचिन्नष्टा महाहवात्
भक्षिताश्चापरे काली शिवदूति मृगाधिपैः। ॐ जय जय मार्कण्डेय पुराणे सावर्णिके मनोन्तरति महात्म्ये जगदम्बार्पणमस्तु। सत्यः संयुज्यमानस्य कामः। दशमोऽध्यायः ध्यानम्। ॐ उत्तत्पहेमरुचिरां रविचन्द्रवह्निनेत्रां धनुस्सरयुतां कुशपाशशूलं रम्ये भुजेश्च दधतीं शिवशक्तिरूपां कामेश्वरी रति भजामि धृतेन्दुलेखां। ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंहितं मन्यमानं बलं चैव शुम्भकृतो ब्रवीद्वचः बलाबले पादुष्टे त्वं मातुर्गे कर्ममावह अन्यासां बलमाश्रित्य युध्यसे याति मारिणी। देव्युवाच एकैवाहं जगत्यत्र द्वितीया कामापरा पश्येता दुष्टमय्येव विसन्त्यो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनो जग्मु रेकैवासितधाम्बिका। देव्याहुचुः अहं विभूत्या बहुभिर्रिह रूपैर्यदासिता तत्सरतं मयैकेव तिष्ठाम्याजो स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य जोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं सर्वर्षेः सिते शास्त्रे सथास्त्रेश्चैव दारुणेः तयोर्युद्धमबुद्भूयः सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतशो मुच्चेयास्तथाम्बिका भुभञ्ज तानि दैत्येन्द्रस्तत्प्रतिघातकर्तुभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी भुभञ्ज लीलये उग्रो हुङ्कारोच्चारणादिभिः। ततः सरस्वतीर्देवी माच्छादयतसोऽसुरः सापि तत्कपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थितान्। ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्युधावत्तदा देवीं दैत्यानामादिपेश्वरः तस्या पतत एवाशु खड्गं चिच्छेद चण्डिकां धनुर्मुक्तेः सितेर्बाणैश्चर्मचार्ककरामलं हताश्वः स तदा दैत्यश्छिन्नधन्वान् विसारथिः जग्राहमुद्गरं घोरमम्बिकानिघनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितेः सरेः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवं देव्यास्तं चापि सा देवी तलेनोरस्यताडयत् तलप्रहारा विहतो निपपात महीतले स दैत्यराजः सहसा पुनरेव रथोत्थितः उत्पत्य च प्रगृह्योच्चैर्गे देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं ते तदा दैत्यश्चण्डिका च परस्परं चक्रतो प्रथमं सिद्धमुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिकाशः उत्पात्य भ्रामयामास चिक्षेपधरणीचले स क्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः भक्ष्यमाणा अभ्यधावत दुष्टात्मा चण्डिका निगनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगताशोः पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन सकलां पृथ्वीं साब्धिं द्वीपां स पर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतिवाप निर्मलं चाभवन्नपः उत्पात मेघः शोल्काये प्रागासस्ते क्षमं ययोः सरितो मार्गवाहिन्यस्तथा संस्त्रस्तभारते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूर्निहते तस्मिन् गन्धर्वालितं जगुः अवादयंस्तथैवान्ये नन्दतुश्चाप्सरोगणाः बभो पुण्यास्तथा वाताः सुप्रभो भूद्विवाकरः जहाज्बलुश्चाग्नयः शान्ताः दिग्जनितस्वनाः। ओम जय जय मार्कण्डेय पुराणे सावर्णिके मनोन्तरति महात्म्ये जगदम्बार्पणमस्तु। सत्या सन्तुयजमानस्य कामः एकादशोऽध्यायः ध्यानम्। ओम बालरविद्युतिमिन्दुकिरीटां तुण्डकुचां नयनत्रयोक्तां स्मेरमुखीं वरदां कुशपाशा पीतिकरां प्रभजे भुवनेशीं
ॐ ऋषिरुवाच देव्या हरे तत्र महासुरेन्द्रे सेन्द्रापुरावनिपुरोगमास्ताम् कात्यायनीं तुष्टुरिष्टलाभाद् विकासी वक्त्राब्जविकासिता साः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातृजगदोऽखिलस्य प्रसीद विश्वेश्वरि पासि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महिषरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयेत दाप्यायते क्लुष्टमलं ज्ञवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रपन्नार्भुवि मुक्तिहेतुः वीर्यः समस्तास्तव देवि भेदः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमं वयेतत् का ते स्तुतिः स्तव्यपरा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणी नमोस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्थे हरे देवी नारायणी नमोस्तुते हंसयुक्त विमानस्थे ब्रह्माणि रूपधारिणे कौशाम्बः क्षरिके देवी नारायणी नमोस्तुते त्रिशूल चंद्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूर कुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणी नमोस्तुते शंखचक्र गदासारंग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे दंष्ट्रधृतवसुंदरे वराह रूपिणी शिवे नारायणी नमोस्तुते नृसिंह रूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोस्तुते किरीटिनी महावज्रे सहस्रनेनोज्ज्वले वृत्रप्राण हरे चेन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हत दैत्य महाबले घोररूपे महारावे नारायणी नमोस्तुते दंष्ट्रा करालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणी नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेधे सरस्वती वरे भूतिबा प्रवितामसि नियते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनी नमोस्तुते ज्वालाकरालमत्युग्र मशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमोस्तुते हिनस्ति दैत्यतेजांसि स्वसेनापुर्या जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानिव असुरासुरग्वसा पङ्कजर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयम् रोगान् शेषान् भवन्ति तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विप्रन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ते एतत् कृतं यत्तदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्या समस्ता विद्यासु शास्त्रेषु विवेकदीपे स्वाद्येषु वाक्येषु चकातु धन्या मम त्वगर्तेति महान्धकारे बिभ्रामयते तद्दैव विश्वम् रक्षांसि यत्रोग्रविशास्तनागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश्ववन्द्या भवते भवन्ते विश्वाश्रयाय त्वयि भक्तिनम्रः देवी प्रसीद परिपालय नोरिभीतिर्नित्यं यथा सुरवधादितुनैव सद्यः पापानि सर्वजगतां प्रसमन्नयासु उत्पातपाकजनितांश्च मोपसर्गान् प्रणतानां प्रसीद त्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामिड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरं यन्मनसित्यथ त्वं शृणुध्वं प्रयच्छामि जगतामुपकारकं देवाहुचुः सर्वाबाधाप्रशमनं त्रैलोक्यस्य अखिलेश्वरे एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेन्तरे प्राप्ते 28मे युगे
शुम्भो निशुम्भश्चैवान्यान्वतपत्येते महासुरौ नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तांस्तु दानवान् रक्ता दन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्बसि मुनिभिः संस्तुता भूमो संभविष्यामि यौनिजा ततः सतेन नेत्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षेमिति मां ततोऽहमखिलं लोकात्मा मात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्ट्रेः प्राणधारकैः शाकम्भरीति विख्यातं तदा यास्यामि अम्भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्या नम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा संख्ये षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम् भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा अवतीर्याहं करिष्यामि यदि संशयम् ओम जय जय मार्कण्डेय पुराणे धावणिकमनन्तरदिमात्रे जगदम्बार्पणमस्तु सत्याः सन्तु यजमानस्य कामः द्वादशोऽध्यायः ध्यानम् ओं विद्युद्धाम समप्रभां मृगपतिं स्कन्धस्थितां भीषणां कन्यां भीकरबालकेटविदसद्धस्ताभिरासेवितां हस्तैश्चक्रगदासिकेटिविशिखां चापं गुणां तर्जनीं बिभ्राणामल्लातिकां सिद्धनां दुर्गां त्रिनेत्रां भजे ॐ देव्युवाच एभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयं मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये मनु तद्वद् कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यं माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रा नरतो योगात् कदाचिच्छं भविष्यति तस्मान् ममेतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्येन मितत् उपसर्गा न शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं समयन् मम यत्रेतत् पठिते सम्यक् नित्यमायतने मम सदा न तद् विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममेतच्चरितम् उच्चार्यं श्राव्यमेव च जानता वापि बलिपूजां तथा कृतां प्रतिच्छिष्याम्यहं प्रेत्या मनिः होमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममेतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्ये सुतान्वितः मनुष्यमत्प्रसादेन भविष्यति न संश्रयः श्रुत्वा ममेतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां शान्ति कर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं मम शृण्वताम् उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नुभिर्द्रष्टुं सुस्वप्नमुपजायते बालग्रहाविभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नूॄणां मैत्रीकरणमुत्तमं दूरवृत्तानामशेषेणां बुलहानिकरं परं रक्षो भूतपिशाचानां पठनादेव नाशनं सर्वं ममेतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैः तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैर्हर्निशम् अन्यैश्च विविधैर्होमैः प्रदानैर्वत्सरेणया
प्रीतिर्मे क्रियते सास्मिन् सकृत्सु चरिते श्रुते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मना कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरीकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणाश्च कृतास्तास्तु प्रयच्छन्तीं शुभं मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वा वृतः शून्यो गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुवातो वा वने वा वनहस्तिभिः राज्ञा क्रोधेन चाघ्नान्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन हसितपोते महार्णवे पतस्तु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममेतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावा सिंहाद्यादस्य वो वैरिणस्तथा दुरादेव पलायन्ते स्मरन्तश्चरितं मम ऋषीदुवाच इति उक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भदेव रिपो युधि जगद्विध्वंसिनी तस्मिन् महोग्रे तूलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमायुजुः एवं भगवती देवी सानिध्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं तयेतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा या चित्ता च विज्ञानं तुष्टावृद्धिं प्रयच्छते व्याप्तं तयेतत्सकलं ब्रह्माण्डं मनुजेश्वरं महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिभवद्यया स्थितिं करोति भूतानां सैव काले सनातिनी भवकाले नूनां सैव लक्ष्मीर्वृद्धिप्रदाग्रहे सेवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम्